ఆత్మకాయ వెంకటేశాయ. శ్రీ వెంకటేశ్వర భక్తి ఛానల్ వీక్షిస్తున్నటువంటి అశేష భక్త జనానీకానికి మహాశివరాత్రి పర్వదిన శుభాకాంక్షలు. ఈ రోజున రుద్రాభిషేక కార్యక్రమాన్ని వీక్షించటానికి సిద్ధంగా ఉన్నటువంటి భక్తజనులందరికీ కూడా రుద్రాభిషేక కార్యక్రమమునకు శుభస్వాగతం. ఈరోజు అత్యంత పరమ పవిత్రమైనటువంటి రోజు, మహాశివరాత్రి పర్వదినం. మనందరికీ తెలుసు పర్వదినం పరమ శివునకు ఎందుకు ప్రీతికరమో. అలనాడు బ్రహ్మా విష్ణువులు ఇరువురు కూడా ఒకరికంటే ఒకరు నేను అధికునంటే నేను అధికునని వారిరువురూ కూడా స్పర్ధతో ఉండగా, ఈ సృష్టి స్థితి సంహార తిరోధాన అనుగ్రహములనేటువంటి పంచకృత్యములు నెరవేర్చేటువంటి ఆ పరమశివుడు స్తంభాకృతిలో వారిరువురి మధ్యలో కూడా వెలుగొందగా, ఈ యొక్క స్తంభం యొక్క మూలాగ్రములు ఎవరైతే తెలుసుకుందురో వారే అధికులని చెప్పి వచించగా, బ్రహ్మదేవుడు హంసవాహనాన్ని అధిష్ఠించి ఊర్ధ్వభాగాన్ని తెలుసుకోవటానికి ప్రయత్నించగా, ఆ విష్ణు పరమాత్మ లింగము యొక్క మూలభాగాన్ని తెలుసుకోవటానికి ప్రయత్నించగా, వారిరువురూ కూడా విఫలమై చివరకు ఎదురుగా నించుని ఉండగా స్తంభము నుండి వెలువడినటువంటి వాక్కులు, ఇది పరమశివుడు, నేను పరమశివునని, ఈ పంచకృత్యములన్నీ కూడా నా చేత జరిపించబడుతున్నాయని చెప్పి తెలుపగా, వారిరువురూ కూడా పరమశివుడి యొక్క గొప్పతనాన్ని తెలుసుకున్నటువంటి రోజు, పరమశివుడు లింగాకృతిలో ఆవిర్భవించినటువంటి రోజు ఈరోజు. అందుకే ఈ రోజుని మహాశివరాత్రి అనేటువంటి పేరుతో మనకు లోకంలో ప్రసిద్ధముగా ఉన్నది. మరి శివరాత్రి రోజున పరమశివుడు లింగాకృతిని దాల్చినటువంటి రోజు కనుక ఆ పరమశివునకు పూజ చేయదలసినటువంటి భక్తజనులందరూ కూడా లింగాకృతిలో పరమశివుని పూజించేటువంటి రోజు కనుక ఈరోజు పరమ పవిత్రమైనటువంటిది. ఈ లింగాకృతిని ఎందువలన ఇంకా విశిష్టమైనటువంటిది అనగా, లీయంతే యత్ర భూతాని నిర్గచ్చంతి యతః పునః తేన లింగం పరం పూజ్యం నిష్కళః పరమశివః. సమస్త ప్రపంచము దేనియందు విలీనమవుతుందో, తిరిగి దేని నుండి ఆవిర్భవిస్తుందో అది ఏ లింగము అని మనకు శాస్త్రములు చెబుతూ ఉన్నవి. అంతేకాదు, యద్యప్యస్తి సదేశస్య పూజాధారమనేకథ తథాపి లింగే నిత్యార్చా సంపూర్ణ ఫలదాయిక అని, శివలింగమును పూజించినట్టయితే సమస్తమును పూజించినటువంటి ఫలితం మనకు లభిస్తుంది అని చెప్పి శాస్త్రములు చెబుతూ ఉన్నాయి. శివలింగార్చన సమోనాస్తి ధర్మోత్ర భువనత్రయే అని కూడా మనకు శాస్త్రం చెబుతూ ఉన్నది. శివలింగమును అర్చించినంత మాత్రములోనే విశేషమైనటువంటి ఫలం మనకు లభిస్తూ ఉంది. మరి మహాశివరాత్రి పర్వదినాన ఆ పరమశివునికి ప్రీతికరమైనటువంటి పరమశివుడు ఆవిర్భవించినటువంటి ఆ లింగాకృతిని పూజించటమే కాదు, అనేక ద్రవ్యముల చేత అనగా క్షీరము, దధి, ఘృతము ఇత్యాది సుగంధ ద్రవ్యములతో పూజించటం ఒక్కొక్క ద్రవ్యం ఒక్కొక్క ఫలితాన్ని మనకు ఇస్తూ ఉన్నది. అంతేకాదు, స్వామివారికి ప్రీతికరమైనటువంటి బిల్వదళములు, రుద్రాక్షలు, విభూతి ఇత్యాదులన్నింటినీ చేత కూడా మనం పూజిస్తాం. వాటి వలన విశేషమైనటువంటి ఫలితం కలుగుతుంది సామాన్య దినములలో. మరి మహాశివరాత్రి పర్వదినాన స్వామివారి యొక్క శిరస్సున కించిత్ జలాన్ని అభిషేకించిన విశేషమైనటువంటి ఫలితం మనకు దక్కుతుంది. సప్తకోటి మహామంత్ర సారభూతం పరాత్పరం శ్రీమత్ పంచాక్షరీ మంత్రం సర్వశ్రుతిషు విశ్రుతం అని కేవలం మనస్సులో ధ్యానిస్తూ పూజిస్తే చాలు విశేష ఫలితం వస్తుంది. మరి వేదములలో ఉత్కృష్టమైనటువంటి మంత్రములు కలిగినటువంటి నమక చమక రుద్రాధ్యాయం చేత పరమశివుని పూజించినట్టయితే విశేషమైనటువంటి ఫలితం వస్తుంది. ఎందుకు అనగా అందున పంచాక్షరి మహామంత్రం దాంట్లో ఇమిడి ఉన్నది. ఆ మంత్రాన్ని మనం పఠిస్తూ స్వామిని అభిషేకించిన సామాన్య జనులు విశేషమైనటువంటి ఫలితాన్ని పొందుతారు అని చెప్పి మనకు తెలుస్తూ ఉన్నది. ఎందువలనగా శివార్పణంచ యద్ద్రవ్యం అనుమాత్రమతఃపరం తద్ద్రవ్యం మేరుతుల్యం వర్ధతే వటబీజవతు అని మనకు శాస్త్రములు తెలుపుతూ ఉన్నాయి. శివునకు అర్పించినటువంటి కించిత్ ద్రవ్యమైనా సరే అది ఏ విధంగా అయితే చిన్నటి బీజం అనగా ఒక విత్తనం ఒక మహావృక్షమై పత్రములు పుష్పములు ఫలములు అందిస్తుందో, మరి స్వామివారికి సమర్పించినటువంటి కించిత్ ద్రవ్యమైనా సరే విశేషమైనటువంటి ఫలితాన్ని ఇస్తుంది. మోక్షార్థీ లభతే మోక్షం పుత్రార్థీ లభతే సుతం అర్ధార్థీ చార్థమాప్నోతి జ్ఞానార్థీ జ్ఞానమాప్నుయాత్. ఇంకా ఎన్ని చెప్పాలి? పరమశివుని పూజించినట్టయితే మోక్షం కోరుకునే వారికి మోక్షము, అలాగే ఇతరమైనటువంటి కామ్యములు కోరుకునేటువంటి వారికి ఇతర కామ్యములన్నీ కూడా సిద్ధిస్తాయి అని చెప్పి మనకు శాస్త్రముల వలన తెలుస్తున్నది. కనుక మహాశివరాత్రి పర్వదినాన మనమందరం కూడా ఆ పరమశివుని భక్తితో శ్రద్ధగా పూజించి ఆ విశేషమైనటువంటి ఫలితాలు మనందరికీ కూడా కలగాలని మనం ప్రార్థిస్తూ అభిషేక కార్యక్రమాన్ని వీక్షిద్దాం. విశేషంగా ఈరోజు రుద్రక్రమార్చన కూడా జరుగుతూ ఉన్నది. భక్తితో శ్రద్ధతో ఆ స్వామికి జరిగేటువంటి కార్యక్రమాన్ని వీక్షిద్దాం. ఓం నమో వెంకటేశాయ. ఓం ఆగమార్థం తు దేవానాం గమనార్థం తు రక్షసాం కురు ఘంటారవం తత్ర దేవతా క్వానలాంఛనం. శ్రీ గురుభ్యో నమః. హరి ఓం. గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనః శృण्वन्नोतिभिः सीदसादనం. श्रीमहागणाधिपतये नमः. प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रियवतु. श्रीमहासरस्वत्यै नमः. आचम्य ओं केशवाय स्वाहा, ओं नारायणाय स्वाहा, ओं माधवाय स्वाहा, ओं गोविंदाय नमः, ओं विष्णवे नमः, ओं मधुसूदनाय नमः, ओं त्रिविक्रमाय नमः, ओं वामनाय नमः, ओं श्रीधराय नमः, ओं हृषीकेशाय नमः, ओं पद्मनाभाय नमः, ओं दामोदराय नमः, ओं संकर्षणाय नमः, ओं वासुदेवाय नमः, ओं प्रद्युम्नाय नमः, ओं अनिरुद्धाय नमः, ओं पुरुषोत्तमाय नमः, ओं अधोक्षजाय नमः, ओं नारसिंहाय नमः, ओं अच्युताय नमः, ओं जनार्दनाय नमः, ओं उपेन्द्राय नमः, ओं हरये नमः, ओं श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमः. उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्म समारभे प्राणानायम्य ओं भूः ओं भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यम् ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. ओमा भोज्योतिरसोमृतं ब्रह्म భూర్భువస్సుభరోం. అందరూ కూడా మమ అనుకోండి. ఉపాత్మక్షయ శ్రీ పరమేశ్వరముద్దిశ్య శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభాభ్యాం శుభే శోభనే ముహూర్తే శ్రీ మహావిష్ణోరాజ్ఞయా ప్రవృత్తమానస్య అద్య బ్రహ్మణः ద్వితీయపరార్ధే శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరోర్దక్షిణదిగ్భాగే శ్రీశైలస్య ఆగ్నేయప్రదేశే కృష్ణాకావేర్యోః మధ్యప్రదేశే తిరుమల తిరుపతి దేవస్థాన సంచాలిత శ్రీ వెంకటేశ్వర వేద విశ్వవిద్యాలయ ప్రాంగణాంతర్గత ధ్యానారామే శ్రీ ఉమామహేశ్వర సన్నిధౌ సమస్త దేవతా బ్రాహ్మణ హరిహర గురుచరణ దైవ సన్నిధౌ అస్మిన్ వర్తమానం వ్యావహారిక చాంద్రమానేన శుభకరునామ సంవత్సరే ఉత్తరాయణే శిశిర ఋతౌ మాఘమాసే కృష్ణపక్షే త్రయోదశ్యాం స్థిరవాసరే శుభనక్షత్రే శుభయోగే శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం శుభతిథౌ శ్రీ పరమేశ్వరముద్దిశ్య శ్రీ పరమేశ్వర ప్రీత్యర్థం. భక్తజనులందరూ కూడా సంకల్పాన్ని పఠించవలసిందిగా విజ్ఞప్తి. श्री उमामहेश्वर देवतानुग्रहेण श्री उमामहेश्वर देवतानुग्रहेण सर्वेषां भक्तजनानां सकलापन्निवृत्तिपूर्वकं समस्तरोगोपशान्त्यर्थं चिन्तितमनोरथसिद्ध्यर्थं क्षेमस्थैर्य धैर्यवीर्य विजया अभया आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ काममोक्ष पुरुषार्थसिद्ध्यर्थं आध्यात्मिक आधिदैविक आधिभौतिक तापत्रय निवृत्त्यर्थं आगामी सूचित सर्वारिष्ट निवृत्त्यर्थं समस्त घोरोपशान्त्यर्थं समस्त दुरितोपशमनार्थं सर्वेषां भक्तजनानां सर्वारिष्ट परिहारद्वारा सर्वाभीष्ट सिद्ध्यर्थं तिरुमल तिरुपति देवस्थानद्वारा संकल्पिते महाशिवरात्रि अभिषेक दीक्षा महोत्सवे श्री उमामहेश्वर देवतामुद्दिश्य श्री उमामहेश्वर देवता प्रीत्यर्थं आचार्य मुखेन लघुन्यासेन पंचामृत स्नान रुद्रक्रमार्चना सहित षोडशोपचार पूजा विधानेन रुद्राभिषेकाख्यं कर्म करिष्यामहे। अथातो रुद्रस्नानाभिषेक विधिं आख्यास्यामः। आत्मनि देवता स्थापयेतु, प्रजनने ब्रह्मा तिष्ठतु, पादयोर्विष्णुस्तिष्ठतु, हस्तयोर्हरस्तिष्ठतु, बाह्वोरिन्द्रस्तिष्ठतु, जठरे अग्निस्तिष्ठतु, हृदये शिवस्तिष्ठतु, कंठे वसवस्तिष्ठन्तु, वक्त्रे सरस्वती तिष्ठतु, नासिकयोर्वायुस्तिष्ठतु, नयनयोश्चन्द्रादित्यौ तिष्ठेतां, कर्णयोरश्विनौ तिष्ठेतां, ललाटे रुद्रास्तिष्ठन्तु, मूर्ध्न्यादित्यास्तिष्ठन्तु, शिरसि महादेवस्तिष्ठतु, शिखायां वामदेवस्तिष्ठतु, पृष्ठे पिनाकी तिष्ठतु, पुरतः शूली तिष्ठतु, पार्श्वयोः शिवाशङ्करौ तिष्ठेतां, सर्वतो वायुस्तिष्ठतु, ततो बहिः सर्वतोऽग्निर्ज्वालामाला परिवृतस्तिष्ठतु, सर्वेष्वङ्गेषु सर्वा देवताः यथास्थानं तिष्ठन्तु, मां रक्षन्तु। अग्निर्मे वाचश्रितयति यथा लिङ्गमङ्गानि संहृष्य। अग्निर्मे वाचश्रितः वाग्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि। दिशो मे श्रोत्रे श्रिताः श्रोत्रगो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रिता शरीरगो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ओषधि वनस्पतयो मे लोमसु श्रिताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले श्रितः बलगो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यौ श्रितः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आत्मा आत्मनि श्रितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनराकूतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः। अथ कलशाराधनं करिष्ये। कलशश्च मुखे विष्णुः कण्ठे रुद्रस्तमाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदो ह्यथर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बुसमाश्रिताः। आकलशेषु धावति पवित्रे परिशिष्यते उक्थैर्यज्ञेषु वर्धते आपो वा इदगो सर्वं विश्वा भूतान्यापः प्राणा वा आपः पशवापोऽन्नमापोऽमृतमापः सम्राडापो विराडापः स्वराडापश्छन्दागस्यापो ज्योतिर्गुष्यापो यजोगुष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवः सुवरापो। गङ्गे च यमुने चैव गोदावरि सरस्वती नर्मदे सिन्धु कावेरि जलेऽस्मिन् सन्निधिं कुरु। श्री उमामहेश्वर पूजार्थं कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवमात्मानं च सम्प्रोक्ष्य सत्यो जातं प्रपद्यामि आसनं समर्पयामि। सत्यो जाताय वै नमो नमः। पादयोः पाद्यं समर्पयामि। भवे भवे नाति भवे भवस्व मां। हस्तयोः अर्घ्यं समर्पयामि। भवोद्भवाय नमः। आचमनीयं समर्पयामि। वामदेवाय नमः। अथ पञ्चामृतस्नानम्। ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम् भवावाजस्य सङ्गथे क्षीरेण स्नपयामि। ॐ दधिक्रामन्नो अकारिषं जिष्णोरश्वस्य वाजिनः सुरभिमामुखाकरप्रणायोगुंशितारिषत्। ॐ शुक्रमसि ज्योतिरसि तेजोऽसि देवो वः सवितोत्पुनः त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्येन स्नपयामि। ॐ मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुदोषसि मधुमत्पार्थिवगोरजः मधुद्योनस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागो अस्तु सूर्यः माध्वीर्गावो भवन्तु नः। मधुना स्नपयामि। ॐ स्वादुः दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्राय वरुणाय भाजवे बृहस्पतये मधुमां अदाभ्यः। शर्करया स्नपयामि। ॐ या फलनेर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पतिः प्रसूतास्तानो मुञ्चन्त्वगुंहसः। रोदकेन स्नपयामि। ॐ आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उशनीरिव मातरः। तस्मा अरङ्गमामभो यस्य क्षयाय जिन्वथ आपो जनयथा जनः। शुद्धोदकस्नानं समर्पयामि। अस्य श्रीरुद्रस्य प्रश्नस्य अघोर ऋषिः अनुष्टुप् छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता। अग्निकरुचरमायामिष्टकायागुं शतरुद्रीये जपाभिषेके विनियोगः। सकलस्य श्रीरुद्राध्यायस्य श्रीरुद्रो देवता। एका गायत्री छन्दः तिस्रोऽनुष्टुभः तिस्रः पङ्क्तयः सप्तानुष्टुभो द्वे जगत्यौ। परमेश्वर ऋषिः श्री उमामहेश्वरप्रसादसिद्ध्यर्थे रुद्राभिषेके विनियोगः। ॐ नमस्तम्भवे च अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः। मयो भवे च दर्शपूर्णमासात्मने तर्जनीभ्यां नमः। नमश्चङ्कराय च चातुर्मास्यात्मने मध्यमाभ्यां नमः। मयस्कराय च निरूढपशुबन्धात्मने अनामिकाभ्यां नमः। नमः शिवाय च ज्योतिष्टोमात्मने कनिष्ठिकाभ्यां नमः। शिवतराय च सर्वक्रत्वात्मने करतलकरपृष्ठाभ्यां नमः। नमश्चम्भवे च अग्निहोत्रात्मने हृदयाय नमः। मयो भवे च दर्शपूर्णमासात्मने शिरसे स्वाहा। नमश्चङ्कराय च चातुर्मास्यात्मने शिखायै वषडु। मयस्कराय च निरूढपशुबन्धात्मने कवचाय हुं। नमः शिवाय च ज्योतिष्टोमात्मने नेत्रत्रयाय वौषडु। शिवतराय च सर्वक्रत्वात्मने अस्त्राय फटु। भूर्भुवस्सुवरोमतिरिग्बन्धः। ध्यानम् आपाताळनभस्थलान्तभुवनब्रह्माण्डमा विस्फुरतु ज्योतिष्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकापृतलोकमीशमनिशं रुद्रानुवाकाञ्जपन् ध्यायेदीप्सिरसिद्धये धृतिपदं विप्रोभिषिञ्चेच्छिवं ब्रह्माण्डव्याप्तदेहा भजते हिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कमृद्धाः कलितशशिकलाश्चण्डकोदण्डहस्ताः चक्षारुद्राक्षभूषा प्रणतभयहराश्चाम्भवा मूर्तिभेदाः रुद्राश्रीरुद्रसूक्तप्रकटितविभवानः प्रगच्छन्तु सौख्यम्। ॐ शञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे धनश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे शीलं च मे वयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे देवादुश्च मे दीर्घायुत्वं च मे मित्रं च मे भयं च मे सुखं च मे शयनं च मे सुषा च मे सुजनं च मे। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो दैशवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या दैशुः शिवतमा शिवं बभूवते धनुः शिवा शरव्याया तपतया नो रुद्रमृणय। या ते रुद्र शिवा तनोरघोरापापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिजाकशीः। यामिषं गिरिशन्तहस्ते बिभर्ष्यस्तमे शिवाङ्गिरित्रतां कुरुमाहिगुंसेः पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमनासत्। अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिजग अहेगुश्च सर्वान्यभयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो अरुण उत बभ्रः सुमङ्गलः। ये चेमागो रुद्राभितो दिक्षुश्रिताः सहस्रशो वैशाखं हेडयीमहे। असौ योऽवसर्पतिनीरग्रीवो विलोहितः। उदैनं गोपादृशन्नदृशन्मुदहार्यः। उदैनं विश्वा भूतानि स दृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः। प्रमुञ्च धन्वनस्तमुभयोरात्रियोर्ज्याम् याश्च देहस्तैषवः पराता भगवो वप। अवदत्य धनुस्तगुं सहस्राक्षशते शुधे। निशीर्यशल्यानां मुखा शिवो नः सुमना भव। विज्यन्धनुः कपर्दिनो विशल्यो बाणवायुं उत। अनेशं नस्येषव आभुरस्य निषङ्गतिः। या देहे तिर्मीढुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्तमयक्ष्मया परिभुज। नमस्ते अस्त्वायुधायानातताय धृष्णवे। उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतरस्मान् मृणक्त विश्वतः। अथो यैषभिस्तवारे अस्मन्निधेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वस्मिञ्जराय कृषीमदेवधीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः सूतायाहञ्जाय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमो उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय व्याधिनः व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृगाविभ्यो जिघागुंसद्भ्यो मुष्कदां पतये नमो नमो सिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्दानां पतये नमो नमो उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषमद्भ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसर्जद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वभ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः। नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्तृंहरीभ्यश्च वो नमो नमः गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुभ्यो धन्वकृद्भ्यश्च वो नमो नमः मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विविष्टाय च नमो मेढुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च ऋषीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च स्पन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धृष्णवे च प्रमशाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च युधिपते च नमस्तेक्ष्मेषवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नेप्याय च नमः सूर्याय च सदस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वश्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च। नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमः हन्द्रे च हरीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवधराय नमः तीर्थ्याय च कोल्याय च नमः पार्याय च भार्याय च नमः प्रधरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः शष्प्याय च फेण्याय च नमस्य गत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किरोशिलाय च क्षयणाय च नमः कवर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च परेष्ठाय च नमः हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरिक्याय च नमो लोप्याय च लप्याय च नमः ऊर्याय च सूर्याय च नमः पर्ण्याय च पर्णशद्याय च नमो अपकुरमाणाय चाभिघ्रते च नमः आख्यते च प्रख्यते च नमो वक्किरिकेभ्यो देवानागो हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः निरहतेभ्यो नमः आमीवत्केभ्यः द्रावे अन्धसस्पदे दरिद्रं नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनामवत् या ते रुद्र शिवा तनोः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागो रुद्राय तवसे कवर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा विश्वपसद्विपदे चतुष्पदे विश्वं पुष्पं ग्रामे अस्मिन्ननातम् मृडानो रुद्रोतनोमयस्महे क्षयद्वीराय नमसा विधेमते यच्छन्तयोश्च मनरायते पिता तदश्यामतव रुद्रप्रणीतौ मानो महान्तमुतमानार्भगं मानौक्षन्तमुतमानौक्षितम् मानवधेः पितरं मोतमातरं प्रियामानस्तनुवो रुद्रलीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषलीरिषः वीरान्मानो रुद्रभामितोऽवधीरः विष्णुन्तो नमसा विधेमते आरात्ते गोघ्न उतपौरुषघ्ने क्षयद्वीराय सुम्नमस्मे ते अस्तु रक्षा च नो अधिजदेव ब्रूह्यथा च नः शर्म यच्छद्विपरहाः सुहिश्वसङ्गर्तसदय्यवानं मृगन्न भीममुपहत्तमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवबन्धुसेनाः परिणो रुद्रस्य हेतुर्वृणक्तपरिद्वेषस्य दुर्मतिरघायोः अवस्थिरामघवद्भ्यस्तनुष्वमेढ्वस्तोकाय तनयाय मृडय मीढष्टमशिवतमशिवो नः सुमना भव परमे वृक्षायुधं निधाय युक्तिं वसान आचरपिनाकं बिभ्रदागहि विकिरितविलाहितनमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निवबन्धुलाः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराशीनामुखाकृति सहस्राणि सहस्रशो ये रुद्राधिभूम्याम् तेषागुं सहस्रयोजने वधन्वानि जन्मसि अस्मिन् महत्यर्णवेन्दरिक्षे भवाधि नीलग्रीवाः श्रीकण्ठाः शर्वाः क्षमाचराः नीलग्रीवाः श्रीकण्ठाः रुद्रा उपश्रिताः ये वृक्षेषु तस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कवर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथिरक्षयैलवृतायं ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः ये एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि जन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वाचा पुरुषंशवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रदेशेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते न मृडयन्तु देयं दुष्मो यश्च नो द्वेष्टितं वोजम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव मृत्योर्मुक्षीयमामृतात् ॐ शान्तिः शान्तिः शान्तिः। अग्नाविष्णो सजोषसे मा वर्धन्तु भाङ्गिरः युम्नैर्वाजेभिरागतम् वाजश्च मे प्रथमश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे सुश्च मे चित्तं च महाधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च महोजश्च मे सहश्च महायुश्च मे जरा च आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगंसि च मे शरीराणि च मे। ज्येष्ठ्यं च महाधिपत्यं च मे मन्यश्च मे भावश्च मे वश्च मे भश्च मे देवा च मे महिमा च मे वरिमा च मे प्रतिभा च मे वर्ष्मा च मे द्राभुजा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे क्रीडश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सोक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मे अर्थं च मे अर्थिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियं च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे सीरं च मे लयश्च मरतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवादश्च मे दीर्घायुत्वं च मे मित्रं च मे भयं च मे सुखं च मे शयनं च मे सोषा च मे सुजनं च मे ऊर्च मे सोरुता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सख्यश्च मे सपीश्च मे कृषश्च मे वृष्टिश्च मे जैत्रं च महोद्भिद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णं च मे पूर्णधरं च मे क्षितिश्च मे कूजवाश्च मे अन्नं च मे क्षुश्च मे बृहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मधुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामागाश्च मे नीवाराश्च मे अश्वा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शृगाश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे द्रवश्च मे श्यामं च मे लोहं च मे अग्निश्च महापश्च मे विरुधश्च महोषधयश्च मे कृष्णपक्ष्यं च मे कृष्णपक्ष्यं च मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे हेमश्च मे युधिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे भूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे अश्विनौ च मे इन्द्रश्च मे मरुदश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे धिरश्च मे इन्द्रश्च मे बोधा च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे अगोंश्च मे रश्मिश्च मे नाभ्यश्च मे धिपतिश्च मे उपागोंश्च मे अन्तर्यामश्च मे इन्द्रवायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थे च मे आग्रगणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ग्रहाश्च मे दिग्राह्याश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे आर्यजनश्च मे इध्मश्च मे बलिश्च मे वेदश्च मे धिष्णियाश्च मे सृजश्च मे तमसाश्च मे ग्रावाश्च मे सर्वश्च मे परवाश्च मे धियवने च मे द्रोणकलशश्च मे वायुव्यानि च मे बोधभृच्च मे आधमनीयश्च मे आग्नेयं च मे हविर्धानं च मे गृहाश्च मे सरश्च मे पुरोडाशाश्च मे पतलाश्च मे बभृतश्च मे सकाकारश्च मे अग्निश्च मे धर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे गजश्च मे दिदिश्च मे द्यौश्च मे शक्वरीं विशिश्च मे यज्ञेन कल्पन्ता पृथ्वी मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे ऋतुश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रियविश्च मे त्रियवी च मे नित्यवाक् च मे नित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे दुर्यवाक् च मे दुर्योही च मे पष्ठवाक् च मे पष्ठौही च मे उक्षा च मे वशा च मे श्रमश्च मे वेहच्च मे रण्वाञ्च मे धेनुश्च मे आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां पानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां विश्रात्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एकादश मे षष्ठ मे पञ्चदश मे सप्तदश मे नवदश मे एकादश मे त्रयोदश मे पञ्चदश मे सप्तदश मे नवदश मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टा। द्वाविंशश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रथमश्चाभिजश्च क्रतुश्च ध्रुवश्च मूर्धा च व्यष्टियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इदानेवहोर्मनुर्यज्ञनेर्बृहस्पतिरक्थामदानिशगुंसशद्विश्वे देवाः सोऽग्रवाचः पृथिवीमातर्मामाहिगुंसेर्मधुमनष्ये मधुजनष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचपत्यासगुंसश्रोषेण्यां मनुष्येभ्यस्तं मा देवा वन्तु शोभायै पितरो न वदन्तु। ॐ शान्तिः शान्तिः शान्तिः। जातवेदसे सुरपापसोमपराधि यतो निदहाति वेदः दुर्गा सिद्धं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसुतरसे नमः। अग्ने त्वं पारयाव्या अस्मान् स्वस्तिभिरत दुर्गा विश्वा ओश्च उर्वे भवा लोकाय तनयाय संयोः विश्वानिनो दुर्गः जातवेदस्सिन्धं नावादुरिराजमर्षि अग्ने अग्निवर्णनदा गृहाणोऽस्माकं बोध्यविदातनूनां प्रजातिकं दहमानमग्रमग्निं भुवे परमां सधस्थात् सर्वपरिषदि दुर्गाणि विश्वाक्षामद्देवोऽतिदुरितात्यग्निः प्रत्योषकमेभ्यो ध्वरेषु नाच्चहो दानव्यस्य सत्सि स्वाञ्चाग्ने विप्रयस्वास्मभ्यं च सौभगमायुधस्व गोभिर्दुष्टमयुधोनिषिक्तं तवेन्द्र विष्णोर्नुसञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवीं लोकयमानयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात्। सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ఆడనే శివుడాడనే ఆడనే శివుడాడనే ఆడనే శివుడు అత్రిజముందర చేడెలుగుములై వేడుక మీరగా ఆడనే శివుడాడనే ఆడినే శివుడు అత్రిజముందర చేడెలుగుములై వేడుక మీరగా ఆడినే శివుడాడనే. విలసిత మృదు పదముల చిరుగజ్జలు ఘలు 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 ఘల్లని మ్రోయ విలసిత మృదు పదముల చిరుగజ్జలు ఘలు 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 ఘల్లని మ్రోయ ఆడనే శివుడాడనే ఆడనే శివుడు అద్రిజముందర చేడెలుగుములై వేడుక మీరగాడనే శివుడాడనే. తకజం తధిమి ధిమితయని గతులు చొల్లుల దులితముగ మొరయ ఆడనే శివుడాడనే. తతకిట తకజం తధిమి ధిమితయని గతులు చొల్లుల దులితముగ మొరయ ఆడనే శివుడాడనే. ఫణిభూషణములు పలుమరు కదలగ గణగణమని మొలగజ్జలు మ్రోయగాడినే శివుడాడినే. ఫణిభూషణములు పలుమరు కదలగ గణగణమని మొలగజ్జలు మ్రోయగ ఆడినే శివుడాడినే. ధణు ధణిత యనుచు గీర్వాణులు నభమున వరుసగ చూడగ ఆడినే శివుడాడినే. తాం తకిట జం తకిట తక జం తారి తకిట తక తాతయ్యనుచును ఆడినే శివుడాడినే. తరిగొండ నృహరి వరమిత్రుడు వామదేవాయ నమః. స్నానం సమర్పయామి. స్నానానంతరం ఆచమనీయం సమర్పయామి. జ్యేష్ఠాయ నమః. వస్త్రం సమర్పయామి. శ్రేష్ఠాయ నమః. ఉపవీతం సమర్పయామి. రుద్రాయ నమః. ఆభరణాన్ని సమర్పయామి. కాలాయ నమః. గంధం సమర్పయామి. కలవికరణాయ నమః. అక్షతాన్ సమర్పయామి. బలవికరణాయ నమః. బిల్వదళం సమర్పయామి. అధ రుద్రక్రమార్చనం. ఓం నమస్తే హే రుద్ర రుద్రమన్యవే మన్యవ ఉతో ఉతో తే ఉతో ఇత్యుతో తైషవే ఇషవే నమః నమ ఇతి నమః. నమస్తే తే అస్తు అస్తు ధన్మనే ధన్మనే బాహుభ్యాం బాహుభ్యాముత బాహుభ్యామితి బాహుభ్యాం ఉత తే ते नमः नम इति नमः। या ते त इषुः इषुः शिवतमा शिवतमा शिवं शिवतमेति शिवतमा शिवं बभूव बभूव ते धनुः धनुरिति धनुः शिवा शरव्या शरव्याया या तव तव तया तया नः नो रुद्र रुद्र मृडय मृडयेति मृडय या ते रुद्र रुद्र शिवा शिवा तनोः तनोरघोरा अघोरा पापकाशिनी अपापकाशिनीत्यपापकाशिनी तया नः नस्तरुवा तरुवा शन्तमया शन्तमया गिरिशन्त शन्तमयेति शन्तमया गिरिशन्ताभि गिरिशन्तेति गिरिशन्त अभिजाकशीः जाकशीहीति जाकशीः यामिषम् इषम् गिरिशन्त गिरिशन्त हस्ते गिरिशन्तेति गिरिशन्त हस्ते बिभर्षि बिभर्ष्यस्तवे अस्तव इत्यस्तवे शिवाङ्गिरित्र गिरित्रताम् गिरित्रेति गिरित्र ताम् कुरु कुरु मा हिगुंसेः हिगुंसेः पुरुषम् पुरुषम् जगत् जगदिति जगत् शिवेन वचसा वचसा त्वा गिरिशा गिरिशाच्छा अच्छा वदामसि वदामसीति वदामसि यथा नः नः सर्वम् सर्वमित् इज्जगत् जगदयक्ष्मम् अयक्ष्मगुं सुमनाः सुमना असत् सुमना इति सोमनाः असदित्यसत् अध्यवोचत् अवोचदधिवक्ता अधिवक्ता प्रथमः अधिवक्तेत्यधिवक्ता प्रथमो दैव्यः दैव्योऽभिषक् भिषगिति भिषक् अहेगुश्च च सर्वान् सर्वान् जम्भयन् जम्भयन् सर्वाः सर्वाश्च च यातु धान्यः इति यातु धान्यः असौ यः यस्ताम्रः ताम्रो अरुणः अरुण उत उत बभ्रुः बभ्रुः सुमङ्गलः सुमङ्गल इति सुमङ्गलः ये च चेमाम् इमानो रुद्राः रुद्रा अभितः अभितो दिक्षु दिक्षु श्रिताः श्रिताः सहस्रशः सहस्रशो वा सहस्रश इति सहस्राशः अवैषाम् एषा गुंहेणः हेण ईमहे ईमह इतीमहे असौ यः योऽपसर्पति अपसर्पति नीलग्रीवः अपसर्पतीत्यवासर्पति नीलग्रीवो विलोहितः नीलग्रीव इति नीलाग्रीवः विलोहित इति विलोहितः उतैनम् एनम् गोपाः गोपा अदृशन् गोपा इति गोपाः अदृशन् अदृशन् अदृशन्नुदहार्यः उदहार्य इत्युदाहार्यः उतैनम् एनम् विश्वा विश्वा भूतानि भूतानि सः स दृष्टः दृष्टो मृडयाति मृडयाति नः न इति नः नमो अस्तु अस्तु नीलग्रीवाय नीलग्रीवाय सहस्राक्षाय नीलग्रीवायेति नीलाग्रीवाय सहस्राक्षाय मेढुषे सहस्राक्षाय सहस्राक्षाय मेढुष इति मेढुषे अथो ये अथो इत्यथो ये अस्य अस्य सत्त्वानः सत्त्वानोऽहम् अहं तेभ्यः तेभ्यो करम् अकरम् नमः नम इति नमः प्रमुञ्च मुञ्च धन्वनः धन्वनस्त्वं तमुभयोः उभयोरात्मयोः आत्मयोर्ज्याम् ज्यामिति ज्याम् याश्च ते ते हस्ते हस्त इषवः इषवः पराः पराताः ता भगवः भगवो वप भगव इति भगावः अपेति वप अवदत्य धनुः अवदत्येत्यवादत्य धनुस्त्वं त्वगुं सहस्राक्ष सहस्राक्ष शते शुधे सहस्राक्षेति सहस्राक्ष शते शुध इति शता इषुधे निशीर्य शल्यानां निशीर्येति निशीर्य शल्यानां मुखा मुखा शिवः शिवो नः नः सुमनाः सुमना भव सुमना इति सुमनाः भवेति भव विज्यं धनुः विज्यमिति वीज्यं धनुः कपर्दिनः कपर्दिनो विशल्यः विशल्यो बाणवान् विशल्य इति विशल्यः बाणवागुं उत बाणवानिति बाणावान् उतेत्युत अनेशन्नस्य अस्येषवः इषव आहुः आहुरस्य अस्य निषङ्गथिः निषङ्गथिरिति निषङ्गथिः या ते हेतिः हेतिर्मेढुष्टम मेढुष्टमहस्ते मेढुष्टमेति मेढुतम हस्ते बभूव बभूव ते ते धनुः धनुरिति धनुः तयास्मान् अस्मान् विश्वतः विश्वतस्तं तमयक्ष्मया अयक्ष्मया परि परिभुज भुजेति भुज नमस्ते ते अस्तु अस्त्वायुधाय आयुधाय अनातताय अनातताय धृष्णवे अनाततायेत्यनातताय धृष्णव इति धृष्णवे उभाभ्यामुत उत ते ते नमः नमो बाहुभ्यां बाहुभ्यां तव बाहुभ्यामिति बाहुभ्यां तव धन्वने धन्वन इति धन्वने परिते ते धन्वनः धन्वनो हेतिः हेतिरस्मान् अस्मान् वृणक्तु वृणक्तु विश्वतः विश्वत इति विश्वतः अथो यः अथो इत्यथो य इषुधिः इषुधिस्तव इषुधिरिषुधिः तवारे आरे अस्मद् अस्मन्नि धेहि धेहितम् तमिदितम् नमो हिरण्यबाहवे हिरण्यबाहवे सेनान्ये हिरण्यबाहव इति हिरण्याबाहवे सेनान्ये दिशाम् सेनान्य इति सेनान्ये दिशाम् च पतये पतये नमः नमो नमः नमो वृक्षेभ्यः वृक्षेभ्यो हरिकेशेभ्यः हरिकेशेभ्यः पशूनाम् हरिकेशेभ्य इति हरिकेशेभ्यः पशूनाम् पतये पतये नमः नमो नमः नमः सस्पिञ्जराय सस्पिञ्जराय त्विषीमते त्विषीमते पथीनाम् त्विषीमत इति त्विषीमते पथीनाम् पतये पतये नमः नमो नमः नमो बभ्रुषाय बभ्रुषाय विव्याधिने विव्याधिनेऽन्नानाम् विव्याधिन इति विव्याधिने अन्नानाम् पतये पतये नमः नमो नमः नमो हरिकेशाय हरिकेशायोपवीतिने हरिकेशायेति हरिकेशाय उपवीतिने पुष्टानाम् उपवीतिन इत्युपवीतिने पुष्टानाम् पतये पतये नमः नमो नमः नमो भवस्य भवस्य हेत्ये हेत्ये जगताम् जगताम् पतये पतये नमः नमो नमः नमो रुद्राय रुद्राय तदाविने आतदाविने क्षेत्राणाम् आतदाविन इत्यातदाविने। क्षेत्राणां पतये पतये नमः नमो नमः नमः सूताय सूतायाहन्त्याय अहन्त्याय वनानां वनानां पतये पतये नमः नमो नमः नमो रोहिताय रोहिताय स्थपतये स्थपतये वृक्षाणां वृक्षाणां पतये पतये नमः नमो नमः नमो मन्त्रिणे मन्त्रिणे वाणिजाय वाणिजाय कक्षाणां कक्षाणां पतये पतये नमः नमो नमः नमो भुवन्तये भुवन्तये वारिवस्कृताय वारिवस्कृताय औषधीनां वारिवस्कृतायेति वारिवः कृताय ओषधीनां पतये पतये नमः नमो नमः नम उच्चैर्घोषाय उच्चैर्घोषाय क्रन्दयते उच्चैर्घोषायेत्युच्चैः घोषाय आक्रन्दयते पत्तीनाम् आक्रन्दयत इत्याक्रन्दयते पत्तीनां पतये पतये नमः नमो नमः नमः कृत्स्नवीताय कृत्स्नवीताय धावते कृत्स्नवीताय कृत्स्नवीताय धावते सत्त्वनां सत्त्वनां पतये पतये नमः नम इति नमः नमः सहमानाय सहमानाय निव्याधिने निव्याधिन आव्याधिनीनां निव्याधिन इति निव्याधिने आव्याधिनीनां पतये आव्याधिनीनामित्याव्याधिनीनां पतये नमः नमो नमः नमः ककुभाय ककुभाय निषङ्गिणे निषङ्गिणे सेनानां निषङ्गिण इति निषङ्गिणे सेनानां पतये पतये नमः नमो नमः नमो निषङ्गिणे निषङ्गिण इषुधिमते निषङ्गिण इति निषङ्गिणे इषुधिमते तस्कराणां इषुधिमते इति इषुधिमते तस्कराणां पतये पतये नमः नमो नमः नमो वञ्चते वञ्चते परिवञ्चते परिवञ्चते स्तायूनां परिवञ्चत इति परिवञ्चते स्तायूनां पतये पतये नमः नमो नमः नमो निचेरवे निचेरवे परिचराय निचेरवैति निचेरवे परिचरायारण्यानां परिचरायेति परिचराय अरण्यानां पतये पतये नमः नमो नमः नमः सृकाविभ्यः सृकाविभ्यो जिघागौसद्भ्यः सृकाविभ्य इति सृकाविभ्यः जिघागौसद्भ्यो मुष्णतां जिघागौसद्भ्य इति जिघागौसद्भ्यः मुष्णतां पतये पतये नमः नमो नमः नमो असिमद्भ्यः असिमद्भ्यो नक्तम् असिमद्भ्य इत्यसिमद्भ्यः नक्तं चरद्भ्यः चरद्भ्यः प्रकृन्तानां चरद्भ्य इति चरद्भ्यः प्रकृन्तानां पतये प्रकृन्तानामिति प्राकृन्तानां पतये नमः नमो नमः नमः उष्णीषिणे उष्णीषिणे गिरिचराय गिरिचराय कुलुञ्चानां गिरिचरायेति गिरिचराय कुलुञ्चानां पतये पतये नमः नमो नमः नम इषुमद्भ्यः इषुमद्भ्यो धन्वाविभ्यः इषुमद्भ्य इति इषुमद्भ्यः धन्वाविभ्यश्च धन्वाविभ्य इति धन्वाविभ्यः च वः वो नमः नमो नमः नम आतन्वानेभ्यः आतन्वानेभ्यः प्रतिदधानेभ्यः आतन्वानेभ्य इत्यातन्वानेभ्यः प्रतिदधानेभ्यश्च प्रतिदधानेभ्य इति प्रतिदधानेभ्यः च वः वो नमः नमो नमः नम आयच्छद्भ्यः आयच्छद्भ्यो विसृजद्भ्यः आयच्छद्भ्य इत्यायच्छद्भ्यः विसृजद्भ्यश्च विसृजद्भ्य इति विसृजद्भ्यः च वः वो नमः नमो नमः नमोऽस्यद्भ्यः अस्यद्भ्यो विद्यद्भ्यः अस्यद्भ्य इत्यस्यद्भ्यः विद्यद्भ्यश्च विद्यद्भ्य इति विद्यद्भ्यः च वः वो नमः नमो नमः नम आसीनेभ्यः आसीनेभ्यः शयानेभ्यः शयानेभ्यश्च च वः वो नमः नमो नमः नमः स्वपद्भ्यः स्वपद्भ्यो जाग्रद्भ्यः स्वपद्भ्य इति स्वपद्भ्यः जाग्रद्भ्यश्च जाग्रद्भ्य इति जाग्रद्भ्यः च वः वो नमः नमो नमः नमस्तिष्ठद्भ्यः तिष्ठद्भ्यो धावद्भ्यः तिष्ठद्भ्य इति तिष्ठद्भ्यः धावद्भ्यश्च धावद्भ्य इति धावद्भ्यः च वः वो नमः नमो नमः नमः सभाभ्यः सभाभ्यः सभापतिभ्यः सभापतिभ्यश्च सभापतिभ्य इति सभापतिभ्यः च वः वो नमः नमो नमः नमो अश्वेभ्यः अश्वेभ्योऽश्वपतिभ्यः अश्वपतिभ्यश्च अश्वपतिभ्य इत्यश्वपतिभ्यः च वः वो नमः नम इति नमः नम आव्याधिनेभ्यः आव्याधिनेभ्यो विविध्यन्तेभ्यः आव्याधिनेभ्य इत्याव्याधिनेभ्यः विविध्यन्तेभ्यश्च विविध्यन्तेभ्य इति विविध्यन्तेभ्यः च वः वो नमः नमो नमः नम उगणाभ्यः उगणाभ्यस्त्रिगुंहदेभ्यः त्रिगुंहदेभ्यश्च वः वो नमः नमो नमः नमो गृत्सेभ्यः गृत्सेभ्यो गृत्सपदेभ्यः गृत्सपदेभ्यश्च गृत्सपदेभ्यैः गृत्सपदेभ्यः वः वो नमः नमो नमः नमो व्रातेभ्यः व्रातेभ्यो व्रातपदेभ्यः व्रातपदेभ्यश्च व्रातपदेभ्य इति व्रातपदेभ्यः वः वो नमः नमो नमः नमो गणेभ्यः गणेभ्यो गणपतिभ्यः गणपतिभ्यश्च गणपतिभ्य इति गणपतिभ्यः वः वो नमः नमो नमः नमो विरूपेभ्यः विरूपेभ्यो विश्वरूपेभ्यः विरूपेभ्य इति विरूपेभ्यः विश्वरूपेभ्यश्च विश्वरूपेभ्य इति विश्वरूपेभ्यः वः वो नमः नमो नमः नमो महद्भ्यः महद्भ्यः क्षुल्लकेभ्यः महद्भ्य इति महतोभ्यः क्षुल्लकेभ्यश्च वः वो नमः नमो नमः नमो रथिभ्यः रथिभ्यो रथेभ्यः रथिभ्य इति रथेभ्यः अरथेभ्यश्च वः वो नमः नमो नमः नमो रथेभ्यः रथेभ्यो रथपतिभ्यः रथपतिभ्यश्च रथपतिभ्य इति रथपतिभ्यः वः वो नमः नमो नमः नमः सेनाभ्यः सेनाभ्यः सेनानिभ्यः सेनानिभ्यश्च सेनानिभ्य इति सेनानीभ्यः वः वो नमः नमो नमः नमः क्षत्रुभ्यः क्षत्रुभ्यः सङ्ग्रहेतृभ्यः क्षत्रुभ्य इति क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च सङ्ग्रहेतृभ्य इति सङ्ग्रहेतृभ्यः वः वो नमः नमो नमः नमस्तक्षभ्यः तक्षभ्यो रथकारेभ्यः तक्षभ्य इति तक्षाभ्यः रथकारेभ्यश्च रथकारेभ्य इति रथकारेभ्यः वः वो नमः नमो नमः नमः कुलालेभ्यः कुलालेभ्यः कर्मारेभ्यः कर्मारेभ्यश्च वः वो नमः नमो नमः नमः पुञ्जिष्टेभ्यः पुञ्जिष्टेभ्यो निषादेभ्यः निषादेभ्यश्च वः वो नमः नमो नमः नमः इषकृद्भ्यः इषकृद्भ्यो धन्वकृद्भ्यः इषकृद्भ्य इति इषकृद्भ्यः धन्वकृद्भ्यश्च धन्वकृद्भ्य इति धन्वकृद्भ्यः वः वो नमः नमो नमः नमो मृगयुभ्यः मृगयुभ्यः स्वनिभ्यः मृगयुभ्य इति मृगयुभ्यः स्वनिभ्यश्च स्वनिभ्य इति स्वनिभ्यः वः वो नमः नमो नमः नमः स्वभ्यः स्वभ्यः स्वपतिभ्यः स्वभ्य इति स्वाभ्यः स्वपतिभ्यश्च स्वपतिभ्य इति स्वपतिभ्यः वः वो नमः नम इति नमः नमो भवाय भवाय च रुद्राय रुद्राय च नमः नमः शर्वाय शर्वाय च पशुपतये पशुपतये च पशुपतये इति पशुपतये च नमः नमो नीलग्रीवाय नीलग्रीवाय च नीलग्रीवाय नीलग्रीवाय च शितिकण्ठाय शितिकण्ठाय च शितिकण्ठाय शितिकण्ठाय च नमः नमः कपर्दिने कपर्दिने च व्युक्तकेशाय व्युक्तकेशाय च व्युक्तकेशाय व्युक्तकेशाय च नमः नमः सहस्राक्षाय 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 शतधन्वने शतधन्वने च शतधन्वने इति शतधन्वने च नमः नमो गिरिशाय गिरिशाय च शिपिविष्टाय शिपिविष्टाय च शिपिविष्टाय शिपिविष्टाय च नमः नमो मेढुष्टमाय मेढुष्टमाय च मेढुष्टमायेति मेढुष्टमाय चेषुमते शिशुमते च शिशुमत इति शिशुमते च नमः नमो ह्रस्वाय ह्रस्वाय च वामनाय वामनाय च नमः नमो बृहते बृहते च वर्षीयसे वर्षीयसे च नमः नमो वृद्धाय वृद्धाय च संवृद्धने संवृद्धने च संवृद्धन इति संवृद्धने च नमः नमो अग्र्याय अग्र्याय च प्रथमाय प्रथमाय च नमः नम आशवे आशवे च चाजिराय अजिराय च नमः नमः शीघ्रियाय शीघ्रियाय च शीभ्याय शीभ्याय च नमः नम ऊर्व्याय ऊर्व्याय चावस्वन्याय अवस्वन्याय च अवस्वन्यायेत्यवस्वन्याय च नमः नमः। स्रोतस्याय स्रोतस्याय च द्वीप्याय द्वीप्याय च चेति च नमो ज्येष्ठाय ज्येष्ठाय च कनिष्ठाय च नमः नमः पूर्वजाय पूर्वजाय च पूर्वजायेति पूर्वाजाय चापरजाय अपरजाय च अपरजायेत्यपराजाय च नमः नमो मध्यमाय मध्यमाय च चापगल्भाय अपगल्भाय च अपगल्भायेत्यपगल्भाय च नमः नमो जघन्याय जघन्याय च बुद्ध्याय बुद्ध्याय च नमः नमः स्वाभ्याय स्वाभ्याय च प्रतिसर्याय प्रतिसर्याय च प्रतिसर्यायेति प्रतिसर्याय च नमः नमो याम्याय याम्याय च क्षेम्याय क्षेम्याय च नमः नमो उर्वर्याय उर्वर्याय च खल्याय खल्याय च नमः नमः श्लोक्याय श्लोक्याय च अवसान्याय अवसान्याय च अवसान्यायेत्यवसान्याय च नमः नमो वन्याय वन्याय च कक्ष्याय कक्ष्याय च नमः नमः श्रवाय श्रवाय च प्रतिश्रवाय प्रतिश्रवाय च प्रतिश्रवायेति प्रतिश्रवाय च नमः नमः आशुषेणाय आशुषेणाय च आशुषेणायेत्याशुसेनाय चाशुरथाय आशुरथाय च आशुरथायेत्याशुरथाय च नमः नमः शूराय शूराय च चावभिन्दते अवभिन्दते च अवभिन्दत इत्यवभिन्दते च नमः नमो वर्मिणे वर्मिणे च वरोधिने वरोधिने च नमः नमो बिल्मिने बिल्मिने च कवचने कवचने च नमः नमः श्रुताय श्रुताय च श्रुतसेनाय श्रुतसेनाय च श्रुतसेनायेति श्रुतसेनाय चेति च नमो दुन्दुभ्याय दुन्दुभ्याय च चाहनन्याय आहनन्याय च आहनन्यायेत्याहनन्याय च नमः नमो धृष्णवे धृष्णवे च प्रवृषाय प्रवृषाय च प्रवृषायेति प्रवृषाय च नमः नमो दूताय दूताय च प्रहिताय प्रहिताय च प्रहितायेति प्रहिताय च नमः नमो निषङ्गिणे निषङ्गिणे च निषङ्गिण इति निसङ्गिणे चेषुधिमते इषुधिमते च इषुधिमत इति इषुधिमते च नमः नमस्तीक्ष्णेषवे तीक्ष्णेषवे च तीक्ष्णेषव इति तीक्ष्णा इषवे चायुधिने आयुधिने च नमः नमः स्वायुधाय स्वायुधाय च स्वायुधायेति सु आयुधाय च सुधन्वने सुधन्वने च सुधन्वन इति सुधन्वने च नमः नमः श्रुत्याय श्रुत्याय च पथ्याय पथ्याय च नमः नमः काट्याय काट्याय च नीप्याय नीप्याय च नमः नमः सूद्याय सूद्याय च सरस्याय सरस्याय च नमः नमो नाद्याय नाद्याय च वैशन्ताय वैशन्ताय च नमः नमः कूप्याय कूप्याय च चावट्याय अवट्याय च नमः नमो वर्ष्याय वर्ष्याय च चावर्ष्याय अवर्ष्याय च नमः नमो मेघ्याय मेघ्याय च विद्युत्याय विद्युत्याय च विद्युत्यायेति विद्युत्याय च नमः नम ईध्रियाय ईध्रियाय च चातप्याय आतप्याय च आतप्यायेत्यातप्याय च नमः नमो वात्याय वात्याय च रेष्मियाय रेष्मियाय च नमः नमो वास्तव्याय वास्तव्याय च वास्तुपाय वास्तुपाय च वास्तुपायेति वास्तुपाय चेति च नमः सोमाय सोमाय च रुद्राय रुद्राय च नमः नमस्ताम्राय ताम्राय च चारुणाय अरुणाय च नमः नमः शङ्गाय शङ्गाय च पशुपतये पशुपतये च पशुपतये पशुपतये च नमः नम उग्राय उग्राय च भीमाय भीमाय च नमः नमो अग्रे वधाय च अग्रे वधायेत्यग्रे वधाय च दूरे वधाय च दूरे वधायेति दूरे वधाय च नमः नमो हन्त्रे च हनीयसे च नमः नमो वृक्षेभ्यो हरिकेशेभ्यो नमः हरिकेशेभ्य इति हरिकेशेभ्यः नमस्ताराय ताराय नमः नमः शम्भवे च शम्भव इति शम्भवे च। च मयो भवे च मयो भव इति मयः भवे च नमः नमः शङ्कराय शङ्कराय च शङ्करायेति शङ्कराय च मयस्कराय मयस्कराय च मयस्करायेति मयः कराय च नमः नमः शिवाय शिवाय च शिवतराय शिवतराय च शिवतरायेति शिवतराय च नमः नमस्तीर्थ्याय तीर्थ्याय च कूल्याय कूल्याय च नमः नमः पार्याय पार्याय च अवार्याय अवार्याय च नमः नमः प्रतरणाय प्रतरणाय च प्रतरणायेति प्रातरणाय चोत्तरणाय उत्तरणाय च उत्तरणायेत्युत्तरणाय च नमः नमः आधार्याय आधार्याय च आधार्यायेत्याधार्याय चालाद्याय आलाद्याय च आलाद्यायेत्यालाद्याय च नमः नमः शुष्प्याय शुष्प्याय च फेन्याय फेन्याय च नमः नमः सिकत्याय सिकत्याय च प्रवाह्याय प्रवाह्याय च प्रवाह्यायेति प्रवाह्याय चेति च नमः हिरण्याय हिरण्याय च प्रपथ्याय प्रपथ्याय च प्रपथ्यायेति प्रपथ्याय च नमः नमः किगोशिलाय किगोशिलाय च क्षयणाय क्षयणाय च नमः नमः कपर्दिने कपर्दिने च पुलस्तये च नमः नमो गोष्ठ्याय गोष्ठ्याय च गोष्ठ्यायेति गोष्ठ्याय च गृह्याय गृह्याय च नमः नमस्ताप्याय तल्प्याय च गेह्याय गेह्याय च नमः नमः काट्याय काट्याय च गह्वरेष्ठाय गह्वरेष्ठाय च गह्वरेष्ठायेति गह्वरेष्ठाय च नमः नमो हृदयाय हृदयाय च निवेश्याय निवेश्याय च निवेश्यायेति निवेश्याय च नमः नमः पागुंसव्याय पागुंसव्याय च रजस्याय रजस्याय च नमः नमः शुष्याय शुष्याय च हरित्याय हरित्याय च नमः नमो लोप्याय लोप्याय च चोलप्याय उलप्याय च नमः नमः ऊर्व्याय ऊर्व्याय च सूर्म्याय सूर्म्याय च नमः नमः पर्ण्याय पर्ण्याय च पर्णशद्याय पर्णशद्याय च पर्णशद्यायेति पर्णशद्याय च नमः नमोऽपगुरमाणाय अपगुरमाणाय च अपगुरमाणायेत्यपगुरमाणाय चाभिघ्नते अभिघ्नते च अभिघ्नत इत्यभिघ्नते च नमः नमः आक्षिदते आक्षिदते च आक्षिदत इत्याक्षिदते च प्रक्षिदते प्रक्षिदते च प्रक्षिदत इति प्राक्षिदते च नमः नमो वः किरिकेभ्यः किरिकेभ्यो देवानां देवानागो हृदयेभ्यः हृदयेभ्यो नमः नमो विक्षीणकेभ्यः विक्षीणकेभ्यो नमः विक्षीणकेभ्य इति विक्षीणकेभ्यः नमो विजिन्वत्केभ्यः विजिन्वत्केभ्यो नमः विजिन्वत्केभ्य इति विजिन्वत्केभ्यः नमः आनिर्हतेभ्यः आनिर्हतेभ्यो नमः आनिर्हतेभ्य इत्यानिर्हतेभ्यः नमः आमीवत्केभ्यः आमीवत्केभ्य इत्यामीवत्केभ्यः द्रापे अन्धसः अन्धसस्पते पते दरिद्रत् दरिद्रं नीललोहित नीललोहितेति नीललोहित येषां पुरुषाणां पुरुषाणामेषाम् येषां पशूनां पशूनां मा भेः भेर्मा मारः अरो मो मो येषां मो इति मो येषां किं किञ्चन चनाममद् आममदित्याममद् या ते रुद्र रुद्र शिवा शिवा तनोः तनोः शिवा शिवा विश्वाह भेषजीति विश्वाह भेषजी शिवा रुद्रस्य रुद्रस्य भेषजी भेषजी तया तया नः नो मृड मृड जीवसे जीवस इति जीवसे इमां रुद्राय रुद्राय तपसे तपसे कपर्दिने कपर्दिने क्षयद्वीराय क्षयद्वीराय क्षयद्वीरायेति क्षयद्वीराय प्रभरामहे भरामहे मतिम्। मतिमिति मतिम् यथा नः नश्यम् शमसत् असद्विपदे द्विपदे चतुष्पदे द्विपद इति द्विपदे चतुष्पदे विश्वम् चतुष्पद इति चतुःपदे विश्वम् पुष्टम् पुष्टम् ग्रामे ग्रामे अस्मिन् अस्मिन्ननातुरम् अनातुरमित्यनातुरम् मृडानः नो रुद्र रुद्रोत उतनः नो मयः मयस्कृधि कृधि क्षयद्वीराय क्षयद्वीराय नमसा क्षयद्वीरायेति क्षयदुवीराय नमसा विधेम विधेम ते त इति ते यच्छं शञ्च चयोः योश्च च मनुः मनुरायजे आयजे पिता आयज इत्यायजे पिता तद् तदश्याम अश्याम तव तव रुद्र रुद्र प्रणीतौ प्रणीताविति प्राणीतौ मानः नो महान्तम् महान्तमुत उत मा मानः नो अर्भकम् अर्भकम् मा मानः न उक्षन्तम् उक्षन्तमुत उत मा मानः न उक्षितम् उक्षितमित्युक्षितम् मानः नो वधीः वधीः पितरम् पितरम् मा मोत उत मातरम् मातरम् प्रियाः प्रिया मा मानः नस्तनुवः तनुवो रुद्र रुद्ररीरिषः रीरिष इति रीरिषः मानः नस्तोके तोके तनये तनये मा मानः न आयुषि आयुषि मा मानः नो गोषु गोषु मा मानः नो अश्वेषु अश्वेषु रीरिषः रीरिष इति रीरिषः वीरान्मा मानः नो रुद्र रुद्रभामितः भामितो वधीः वधीर्हविष्मन्तः हविष्मन्तो नमसा नमसा विधेम विधेम ते त इति ते आरात्ते ते गोघ्ने गोघ्न उत गोघ्न इति गोघ्ने उत पूरुषघ्ने पूरुषघ्ने क्षयद्वीराय पूरुषघ्न इति पूरुषघ्ने क्षयद्वीराय सुम्नम् क्षयद्वीरायेति क्षयद्वीराय सुम्नमस्मे अस्मे ते अस्मे इत्यस्मे ते अस्तु अस्त्वित्यस्तु रक्षा च नः नो अधि अधि च देव देव ब्रूहि ब्रूह्यथ अधा च नः नः शर्म शर्म यच्छ यच्छ द्विबर्हाः द्विबर्हा इति द्विबर्हाः स्तुहि श्रुतम् श्रुतम् गर्तसदम् गर्तसदम् युवानम् गर्तसदमिति गर्तासदम् युवानम् मृगम् मृगम् न भीमम् भीममुपहत्नुम् उपहत्नुमुग्रम् उग्रमित्युग्रम् ऋणाय जरित्रे जरित्रे रुद्र रुद्रस्तवानः स्तवानो अन्यम् अन्यम् ते ते अस्मद् अस्मन्नि निवपन्तु वपन्तु सेनाः सेना इति सेनाः परिणः नो रुद्रस्य रुद्रस्य हेतिः हेतिर्वृणक्तु वृणक्तु परि परिद्वेषस्य द्वेषस्य दुर्मतिः दुर्मतिरखायोः दुर्मतिरिति दुर्मतिः अखायोरित्यखायोः अपस्थिरा स्थिरा मघवद्भ्यः मघवद्भ्यस्तनुष्व मघवद्भ्यैति मघवद्भ्यः तनुष्व मेढ्वः मेढ्वस्तोकाय तोकाय तनयाय तनयाय मृडय मृडयेति मृडय मीढुष्टम शिवतम मीढुष्टमेति मीढुः तम शिवतम शिवः शिवतमेति शिवतम शिवो नः सुमनाः सुमना भव सुमना इति सुमनाः भवेति भव परमे वृक्षे वृक्ष आयुधम् आयुधम् निधाय निधाय कृत्तिम् निधायेति निधाय कृत्तिम् वसानः वसानः आचर चर पिनाकम् पिनाकम् बिभ्रत् बिभ्रदा आगहि गहीति गहि विकिरित विलोहित विकिरितेति विकिरित विलोहित नमः विलोहितेति विलोहित नमस्ते ते अस्तु अस्तु भगवः भगव इति भगावः यास्ते ते सहस्रम् सहस्रगो हेतयः हेतयोऽन्यम् अन्यमस्मत् अस्मन्नि निवपन्तु वपन्तु ताः ता इति ताः सहस्राणि सहस्रधा सहस्रधा बाहुवोः सहस्रधेति सहस्राधा बाहुवोस्तव तव हेतयः हेतय इति हेतयः तासामीशानः ईशानो भगवः भगवः पराचीना भगव इति भगावः पराचीना मुखा मुखा कृधि कृधीति कृधि सहस्राणि सहस्रशः सहस्रशो ये सहस्रश इति सहस्राशः ये रुद्राः रुद्राधि अधिभूम्याम् भूम्यामिति भूम्याम्। तेषागुं सहस्रयोजने सहस्रयोजने वा सहस्रयोजन इति सहस्रयोजने अवधन्वानि धन्वानि तन्मसि तन्मसीति तन्मसि अस्मिन् महति महत्यर्णवे अर्णवेऽन्तरिक्षे अन्तरिक्षे भवाः भवाधि अधीत्यधि नीलग्रीवाः शितिकण्ठाः नीलग्रीवा इति नीलाग्रीवाः शितिकण्ठाः शर्वाः शितिकण्ठा इति शितिकण्ठाः शर्वा अधः अधः क्षमाचराः क्षमाचरा इति क्षमाचराः नीलग्रीवाः शितिकण्ठाः नीलग्रीवा इति नीलाग्रीवाः शितिकण्ठा दिवम् शितिकण्ठा इति शितिकण्ठाः दिवगो रुद्राः रुद्रा उपश्रिताः उपश्रिता इत्युपाश्रिताः ये वृक्षेषु वृक्षेषु सस्पिञ्जराः सस्पिञ्जरा नीलग्रीवाः नीलग्रीवा विलोहिताः नीलग्रीवा इति नीलाग्रीवाः विलोहिता इति विलोहिताः ये भूतानां भूतानामधिपतयः अधिपतयो विशिखासः अधिपतय इत्यधिपतयः विशिखासः कपर्दिनः विशिखास इति विशिखासः कपर्दिन इति कपर्दिनः ये अन्नेषु अन्नेषु विविध्यन्ति विविध्यन्ति पात्रेषु विविध्यन्तीति विविध्यन्ति पात्रेषु पिबतः पिबतो जनान् जनानिति जनान् ये पथां पथां पथिरक्षयः पथिरक्षय ऐलभृदाः पथिरक्षय इति पथिरक्षयः ऐलभृदा यव्युधः यव्युध इति यव्युधः ये तीर्थानि तीर्थानि प्रचरन्ति प्रचरन्ति सृकावन्तः प्रचरन्तीति प्राचरन्ति सृकावन्तो निषङ्गिणः सृकावन्त इति सृकावन्तः निषङ्गिण इति निसङ्गिनः य एतावन्तः एतावन्तश्च च भूयागुंसः भूयागुंसश्च च दिशः दिशो रुद्राः रुद्रा वितस्थिरे वितस्थिर इति वितस्थिरे तेषागुं सहस्रयोजने सहस्रयोजने वा सहस्रयोजन इति सहस्रयोजने अवधन्वानि धन्वानि तन्मसि तन्मसीति तन्मसि नमो रुद्रेभ्यः रुद्रेभ्यो ये पृथिव्यां पृथिव्यां ये अन्तरिक्षे ये दिवि दिवि येषामन्नम् अन्नं वातः वातो वर्षं वर्षमिषवः इषवस्तेभ्यः तेभ्यो दश दश प्राचीः प्राचीर्दश दश दक्षिणा दक्षिणा दश दश प्रतीचीः प्रतीचीर्दश दशोदीचीः उदीचीर्दश दशोर्ध्वाः ऊर्ध्वास्तेभ्यः तेभ्यो नमः नमस्ते तेनः नो मृडयन्तु मृडयन्तु ते यं यं विष्मः विष्मो यः यश्च नः नो द्वेष्टि द्वेष्टितं तं वः वो जम्भे जम्भे दधामि दधामीति दधामि। बलाय नमः। धूपमाघ्रापयामि। बलप्रमथनाय नमः। दीपं दर्शयामि। धूपदीपानन्तरम् आचमनीयं समर्पयामि। नैवेद्यं सर्वभूतदमनाय नमः। ओं भूर्भुवस्सुवः श्री उमामहेश्वरस्वामिने नमः। नारिकेलसकलसहित अमृतफलानि निवेदयामि। ओं प्राणाय स्वाहा, ओं अपानाय स्वाहा, ओं ध्यानाय स्वाहा, ओं उदानाय स्वाहा, ओं समानाय स्वाहा। पानीयं समर्पयामि। अमृताभिधारमसि उत्तराभासं समर्पयामि। हस्तौ प्रक्षालयामि, पादौ प्रक्षालयामि। आचमनीयं समर्पयामि। मनोन्मनाय नमः। ताम्बूलं समर्पयामि। नीराजनम्। अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। सम्राजं च विराजं चाभिश्रीर्याचनो गृहे लक्ष्मीराष्ट्रस्य या मुखे तया मासगो सृजामसि। नीराजनं दर्शयामि। नीराजनानन्तरम् आचमनीयं समर्पयामि। हर नमः पार्वतीपतये हर हर महादेव। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात्। मन्त्रपुष्पं समर्पयामि। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। आत्मप्रदक्षिणं समर्पयामि। पुनः पूजां करिष्ये। छत्रमाच्छादयामि, चामराभ्यां वेजयामि, नृत्यं दर्शयामि, गीतं श्रावयामि, आन्दोलिका आरोहयामि, समस्तराजोपचार शक्त्युपचार भक्त्युपचार पूजाः समर्पयामि। यस्य स्मृत्या च नामोक्त्यादपः पूजाक्रियादिषु न्यूनं सम्पूर्णदाम्यादि सत्यो वन्दे रमेश्वरं। मन्त्रहीनं क्रियाहीनं भक्तिहीनं महेश्वर यत्पूजनं मया देव परिपूर्णं तनुस्तरे। अनेन लघुन्यासपूर्वकरुद्राभिषेचनेन भगवान् सर्वात्मकः श्री उमामहेश्वरः सुप्रीणातु। ఏతత్ఫలం పరమేశ్వరార్పణమస్తు. భక్తజనులందరూ కూడా క్షమాప్రార్థనను పలకవలసిందిగా విజ్ఞప్తి. కరచరణకృతం వా కరచరణకృతం వా కర్మ వాక్కాయజం వా కర్మ వాక్కాయజం వా శ్రవణనయనజం వా శ్రవణనయనజం వా మానసం వా పరాధం మానసం వా పరాధం విహితమవిహితం వా విహితమవిహితం వా సర్వమేతత్ క్షమస్వ సర్వమేతత్ క్షమస్వ. జయ జయ కరుణాబ్ధే జయ జయ కరుణాబ్ధే శ్రీ మహాదేవ శంభో శ్రీ మహాదేవ శంభో. సూర్య చంద్రాగ్నినేత్రాయ నమః కైలాసవాసినే అంబికా ప్రాణనాథాయ మహాదేవాయ మంగళం. శ్రియఃకాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకటనివాసాయ శ్రీనివాసాయ మంగళం. ఓం నమః శివాయ. ఓం నమః శివాయ. ఓం నమః శివాయ. ఓం నమః.